श्रीगुरुभ्यो नमः। हरिः ओम्। युञ्जानः प्रथमं मनः मनस्तत्त्वाय सविता धियः धिय इति धियः ज्योतिर्निचाय्य पृथिव्याः निचाय्येति निचाय्य पृथिव्या अध्या आभरते अभरदित्यभरते युक्त्वा मनसा देवान् सुवर्यतः यतो धिया दिवमिति दिवम् बृहज्योतिः करिष्यतः सविता प्रसुवाति तानि युक्तेन मनसा वयं देवस्य सवितुः सव इति सवे सुवर्गेयाय शक्त्यै सुवर्गेयायेति सुवः गेयाय शक्त्या इति शक्त्यै युञ्जते मन उत युञ्जते धियो विप्रस्य बृहतो विपश्चित इति विपश्चितः होत्रा दधे वयुनाविदेकः वयुनाविदिति वयुनावित् एक मही देवस्य सवितुः परिष्टुतिरिति परिस्तुतिः युजेवां ब्रह्म नमोभिरिति नमःभिः श्लोकायन्ति पथ्येव इव सूरा इति सूराः शृण्वन्ति विश्वे अमृतस्य पुत्रा ये धामानि दिव्यानि तस्थुरिति तस्थुः यस्य प्रयाणमिति प्रयाणम्
अन्वन्ये अन्य इत इत्ययोः ययुर्देवाः देवा देवस्य देवस्य महिमानम् महिमानमर्चतः अर्चत इत्यर्चतः यः पार्थिवानि पार्थिवानि विममे विममे सः विमम इति विममे स एतशः एतशो रजागुंसि रजागुंसि देवः देवः सविता सविता महित्वना महित्वनेति महित्वना देवसवितः सवितः प्रसुवा सुवयज्ञम् यज्ञम् प्रसुवा सुवयज्ञपतिम् यज्ञपतिम् भगाय यज्ञपतिमिति यज्ञपतिम् भगाय दिव्यः दिव्यो गन्धर्वः गन्धर्व इति गन्धर्वः केतपूः केतम् केतपूरिति केतपूः केतन्नः नः पुनातो पुनातो वाचः वाचस्पतिः पतिर्वाचम् वाचमद्य अद्य स्वदाति स्वदाति नः न इति नः इमन्नः नो देवा देवसवितः सवितर्यज्ञम् यज्ञम् प्रसुवा सुमदेवायुवम् देवायुवगुं सखिविदम् देवायुवमिति देवायुवम् सखिविदगुं सत्राजितम् सखिविदमिति सखिविदम् सत्राजितम् धनजितम् सत्राजितमिति सत्राजितम् धनजितगुं सुवर्जितम् धनजितमिति धनजितम् सुवर्जितमिति सुवहाजितम् ऋचास्तोमम् स्तोमगुंसम् समर्थय अर्धय गायत्रेण गायत्रेण रथन्तरम् रथन्तरमिति रथम् परम् बृहद्गायत्रवर्तनी गायत्रवर्तनीति गायत्रवर्तनी देवस्य त्वा सविदुः सविदुः प्रसवे प्रसवेश्विनोः प्रसव इति प्रसवे अश्विनोर्बाहुभ्याम् बाहुभ्याम् पूष्णः बाहुभ्यामिति बाहुभ्याम् पूष्णो हस्ताभ्याम् हस्ताभ्याम् गायत्रेण गायत्रेण छन्दसा छन्दसा आददे ददेङ्गिरस्वद अंगिरस्वदभ्रिः अभ्रिरसि असि नारिः
नारिरसि असि पृथिव्याः पृथिव्याः सधस्थात् सधस्थादग्निम् सधस्थादिति सधस्थात् अग्निम् पुरेष्यम् पुरेष्यमङ्गिरस्वत् अङ्गिरस्वदा आभरा भरारेष्टुभेन त्रयेष्टुभेन त्वा छन्दसा छन्दसा आददे ददेङ्गिरस्वत् अङ्गिरस्वद्बभ्रिः बभ्रिरसि असि नारिः नारिरसि असि पृथिव्याः त्वया स्वयम् वयगुं सधस्थे सधस्थ आ सधस्थ इति सधस्थे आग्निम् अग्निगुं शकेम शकेम खनितुम् खनितुम् पुरेष्यम् पुरेष्यम् जागतेन जागतेन त्वा छन्दसा छन्दसा आददे ददेङ्गिरस्वत् अङ्गिरस्वद्हस्ते हस्त आधाय आधाय सविता आधायेत्याधाय सविता बिभ्रद बिभ्रदभ्रिम् अभ्रिगुम् हिरण्ययीम् हिरण्ययीमिति हिरण्ययीम् तया ज्योतिः ज्योतिरजस्रम् अजस्रमित् इदग्निम् अग्निम् खात्वी खात्वीनः न आभरा भरानुष्टुभेन आनुष्टुभेन त्वा आनुष्टुभेनेत्यानुष्टुभेन त्वा छन्दसा छन्दसा आददे ददेङ्गिरस्वत् अङ्गिरस्वदित्यङ्गिरस्वत् इमामगृह्णन् अगृह्णन् रशनामृतस्य ऋतस्य पूर्वे पूर्वायुषि आयुषि विदधेषु विदधेषु कव्या कव्येति कव्या तया देवाः देवाः सुतम् सुतमा आबभूवुः बभूवुर्ऋतस्य ऋतस्य सामन्सरम् सरमारपन्ति आरपन्तीत्यारपन्ति प्रतोक्तम् वाजिन् प्रतोक्तमिति प्रातोक्तम् वाजिन्ना आद्रव द्रववरिष्ठा वरिष्ठामनो अनुसंवतम् संवतमिति संवतम् दिविते ते जन्म जन्म परमम् परममन्तरिक्षे अन्तरिक्षे नाभिः नाभिः पृथिव्या पृथिव्यामधि अधियोनिः योनिरिति योनिः विन्ध्याधागुं रासभम् रासभम् युवम् युवमस्मिन् अस्मिन् यामे यामे वृषण्वसु वृषण्वसु इति वृषण्वसु अग्निम् भरन्तम् भरन्तमस्मयम् अस्मयमित्यस्मायुम्
योगे योगे तमस्तरम् योगे योग इति योगे योगे तमस्तरम् वाजे वाजे तमस्तरमिति तमहातरम् वाजे वाजे हवामहे वाजे वाजे इति वाजे वाजे हवामह इति हवामहे सखाय इन्द्रम् इन्द्रमोदये ओदय इत्योदये प्रदोर्वन्ना प्रदोर्वन्निति प्रातोर्वन्न ये ह्यवक्रामन्न अवक्रामन्न शस्तिः अवक्रामन्नित्यवाक्रामन्न अशस्ति रुद्रस्य रुद्रस्य गाणपत्यात् गाणपत्यान्मयो भूः गाणपत्यादिति गाणपत्यात् मयो भूरा मयो भूरिति मयः भूः एहि इहीतिः उर्वन्तरिक्षम् अन्तरिक्षमनु अन्विः इह स्वस्तिकव्योतिः स्वस्तिकव्योतिरभयानि स्वस्तिकव्योतिरिति स्वस्तिकव्योतिः अभयानि गृह्णवन् गृह्णवन्निति गृह्णवन् पूष्णा सयुजा सयुजा सह सयुजेति सायुजा सहेति सह पृथिव्याः सधस्थात् सधस्थादग्निम् सधस्थादिति सधास्थात् अग्निम् पुरेष्यम् पुरेष्यमङ्गिरस्वत् अङ्गिरस्वदच्छ अच्छेह्यग्निम् अग्निम् पुरेष्यम् पुरेष्यमङ्गिरस्वत् अङ्गिरस्वदच्छ अच्छेमः इमोऽग्निम् अग्निम् पुरेष्यम् पुरेष्यमङ्गिरस्वत् अङ्गिरस्वद्भरिष्यामः भरिष्यामोऽग्निम् अग्निम् पुरेष्यम् पुरेष्यमङ्गिरस्वत् अङ्गिरस्वद्भरामः भराम इति भरामः अन्वग्निः अग्निरुषसाः उषसामग्रम् अग्रमख्यत् अख्यदनो अन्वहानि अहानि प्रथमः प्रथमो जातवेदाः जातवेदा इति जातवेदाः अनुसूर्यस्य सूर्यस्य पुरुत्रा पुरुत्रा च पुरुत्रेति पुरुत्रा च रश्मीन् रश्मीननो अनुद्यावा पृथिवी द्यावा पृथिवी द्यावा पृथिवी इति द्यावा पृथिवी आदताना ततानेति तताना आगत्य वाजी आगत्येत्यागत्य वाज्यध्वनः अध्वनः सर्वाः सर्वामृधः मृधो विधोनुते धोनुत इति धोनुते अग्निगुं सधस्थे सधस्थे महति सधस्थ इति सधास्थे महति चक्षुषा चक्षुषानि निचिकीषते चिकीषत इति चिकीषते आक्रम्य वाजिन् आक्रम्येत्याक्रम्य वाजिन् पृथिवीम् पृथिवीमग्निम् अग्निमिच्छ इच्छ रुचा रुचा त्वम् त्वमिति त्वम् भूम्या वृत्ताय वृत्वाय नः नो ब्रूहि ब्रूहि यतः यतः खनाम खनामतम् तम् वयम् वयमिति वयम् यौस्ते ते पृष्ठम् पृष्ठम् पृथिवी पृथिवी सधस्थम् सधस्थमात्मा सधस्थमिति सधास्थम् आत्मान्तरिक्षम् अन्तरिक्षगुं समुद्रः समुद्रस्ते
ते योनिः योनिरिति योनिः विख्याय चक्षुषा विख्यायेति वीख्याय चक्षुषा त्वम् अभितिष्ठ तिष्ठ पृतन्यतः पृतन्यत इति पृतन्यतः उत्क्राम क्राम महते महते सौभगाय सौभगायास्मात् अस्मादास्थानात् आस्थानात् द्रविणोदाः आस्थानादित्यास्थानात् द्रविणोदा वाजिन् द्रविणोदा इति द्रविणः दाः वाजिन्निति वाजिन् वयज्ञस्याम स्याम सुमतौ सुमतौ पृथिव्याः सुमताविति सोमतौ पृथिव्या अग्निम् खनिष्यन्तः खनिष्यन्त उपस्थे उपस्थे अस्याः उपस्थ इत्युपस्थे अस्या इत्यस्याः उदक्रमेत् अक्रमेत् द्रविणोदाः द्रविणोदा वाजी द्रविणोदा इति द्रविणः दाः वाज्यर्वा अर्वाणः अकस्सः स लोकम् लोकगुम् सुकृतम् सुकृतम् पृथिव्याः सुकृतमिति सुकृतम् पृथिव्या इति पृथिव्याः ततः खनेम खनेम सुप्रतीकम् सुप्रतीकमग्निम् सुप्रतीकमिति सुप्रतीकम् अग्निगुम् सुवः सुवो रुहाणाः रुहाणाधि अधिनाके नाक उत्तमे उत्तम इत्युत्तमे अपो देवीः देवीरुप उपसृज सृज मधुमतीः मधुमतेरयक्ष्माय मधुमतेरिति मधुमतीः अयक्ष्माय प्रजाभ्यः प्रजाभ्य इति प्राजाभ्यः तासागस्थानात् स्थानादुत उज्जिहताम् जिहतामोषधयः ओषधयः सुपिप्पलाः सुपिप्पला इति सुपिप्पलाः जिघर्म्यग्निम् अग्निम् मनसा मनसा घृतेन घृतेन प्रतिक्ष्यन्तम् प्रतिक्ष्यन्तम् भुवनानि प्रतिक्ष्यन्तमिति प्रतीक्ष्यन्तम् भुवनानि विश्वा विश्वेति विश्वा पृथन्तिरश्च तिरश्च वयसा वयसा बृहन्तम् बृहन्तम् यजिष्ठम् यजिष्ठमन्नम् अन्नको रभसम् रभसम् विदानम् विदानमिति विदानम् आत्वा त्वा जिघर्मि जिघर्मि वचसा वचसा घृतेन घृतेन रक्षसा रक्षसा मनसा मनसा तत् तज्जुषस्व जुषस्वेति जुषस्व मर्यश्री स्पृहयद्वर्णः मर्यश्रीरिति मर्याश्रीः स्पृहयद्वर्णो अग्निः स्पृहयद्वर्ण इति स्पृहयत् वर्णः अग्निर्न नाभिमृषे अभिमृषे तनुवा अभिमृष इत्यभिमृषे तनुवा जरहृषाणः जरहृषाण इति जरहृषाणः परिवाजपतिः वाजपतिः कविः वाजपतिरिति वाजापतिः कविरग्निः अग्निर्हव्यानि हव्यान्यक्रमेत् अक्रमेदित्यक्रमेत् दधद्रत्नानि रत्नानि दासुषे दासुष इति दासुषे परित्वा त्वाग्ने अग्ने पुरम् पुरम् वयम् वयम् विप्रम् विप्रगुंसहस्य सहस्य धीमहि धीमहीति धीमहि धृषद्वर्णम् दिवे दिवे धृषद्वर्णमिति धृषद्वर्णम्
दिवे दिवे भेत्तारम् दिवे दिभगिति दिवे दिवे भेत्तारम् भङ्गुरावतः भङ्गुरावत इति भङ्गुरावतः त्वमग्ने अग्ने द्युभिः द्युभिस्त्वम् द्युभिरिति द्युभिः त्वमासु शुक्षणिः आसु शुक्षणिस्त्वम् त्वमद्भ्यः अद्भ्यस्त्वम् अद्भ्य इत्यद्भ्यः त्वमश्मनः अश्मनस्परि परीति परि त्वम् वनेभ्यः वनेभ्यस्त्वम् त्वमौषधीभ्यः ओषधीभ्यस्त्वम् ओषधीभ्य इत्योषधीभ्यः त्वम् नृणान् नृपते नृपते जायसे नृपद इति नृपते जायसे शुचिः शुचिरिति शुचिः देवस्य त्वा सवितुः सवितुः प्रसवे प्रसवेश्विनोः प्रसव इति प्रसवे अश्विनोर्बाहुभ्याम् बाहुभ्याम् तूष्णः बाहुभ्यामिति बाहुभ्याम् तूष्णो हस्ताभ्याम् हस्ताभ्याम् पृथिव्याः सधस्थे सधस्थेऽग्निम् सधस्थ इति सधस्थे अग्निम् पुरेष्यम् पुरेष्यमङ्गिरस्वत् अङ्गिरस्वत् खनामि खनामीति खनामि ज्योतिष्मन्तम् त्वाग्ने अग्ने सुप्रतीकम् सुप्रतीकमजस्रेण सुप्रतीकमिति सुप्रतीकम् अजस्रेण भानुना भानुना दीद्यानम् दीद्यानमिति दीद्यानम् शिवम् प्रजाभ्यः प्रजाभ्यो हि पुंसन्तम् प्रजाभ्य इति प्रजाभ्यः अहिपुंसन्तम् पृथिव्याः पृथिव्याः सधस्थे सधस्थेऽग्निम् सधस्थ इति सधस्थे अग्निम् पुरेष्यम् पुरेष्यमङ्गिरस्वत् अङ्गिरस्वत् खनामि खनामीति खनामि अपाम् पृष्ठम् पृष्ठमसि असि सप्रथाः सप्रथा उरु सप्रथा इति सप्रथाः उर्वग्निम् अग्निम् हरिष्यत् हरिष्यदपरावपिष्ठम् अपरावपिष्ठमित्यपरावपिष्ठम् वर्धमानम् महः महा आच च पुष्करम् पुष्करम् दिवः दिवो मात्रया मात्रया वरिणा वरिणा प्रथस्व प्रथस्वेति प्रथस्व शर्म च स्थः स्थो वर्म वर्म च स्थः स्थो अच्छिद्रे अच्छिद्रे बहुले अच्छिद्रे इत्यच्छिद्रे बहुले उभे बहुले इति बहुले उभे इत्युभे व्यजस्वती सम् व्यजस्वती इति व्यजस्वती संवसाथाम् वसाथाम् भर्तम् भर्तमग्निम् अग्निम् पुरेष्यम् पुरेष्यमिति पुरेष्यम् संवसाथाम् वसाथागम् सुवर्विदा सुवर्विदा समीची सुवर्विदेति सुवः विदा समीची उरसा समीची इति समीची उरसात्मना त्वनेदित्मना अग्निमन्तः अन्तर्भरिष्यन्ति भरिष्यन्ति ज्योतिष्मन्तम् ज्योतिष्मन्ति भरिष्यन्ति ज्योतिष्मन्तमजस्रम् अजस्रमित् इति पुरेष्योऽसि
असि विश्वभराः विश्वभरा इति विश्वभराः अथर्वात्वा त्वा प्रथमः प्रथमोनिः निरमन्थत् अमन्थदग्ने अग्ने इत्यग्ने त्वामग्ने अग्ने पुष्करात् पुष्करादधि अद्यथर्वा अथर्वाणिः निरमन्थत अमन्थतेत्यमन्थत मूर्ध्ना विश्वस्य विश्वस्य वाघतः वाघत इति वाघतः तमो त्वा दध्यङ् दध्यङ् ऋषिः ऋषिः पुत्रः पुत्र ईधे ईधे अथर्वणः अथर्वण इत्यथर्वणः वृत्रहणम् पुरन्दरम् वृत्रहणमिति वृत्राहनम् पुरन्दरमिति पुरन्दरम् तमो उत्वा पाथ्यः पाथ्यो वृषाः वृषासम् समीधे ईधे दस्योहन्तमम् दस्योहन्तममिति दस्योहन्तमम् धनञ्जयगुं रणे रणे धनञ्जयमिति धनम् जयम् रणे रण इति रणे रणे सीदहोतः होतस्वे स्वो लोके लोके चिकित्वान् स्वादया स्वादया यज्ञम् यज्ञगुम् सुकृतस्य सुकृतस्य योनौ सुकृतस्येति सुकृतस्य योनाविधि योनौ देवावीर्देवान् देवावीरिति देवावीः देवान् हविषा हविषा यजासि यदास्यग्ने अग्ने बृहत् बृहद्यजमाने यजमाने वयः वयोधाः धा इति धाः निहोता होता होदृषदने होदृषदने विधानः होदृषदन इति होदृषदने विधानस्त्वेषः त्वेषो दीदिवान् दीदिवागुम् असदत् असदत् सुदक्षः सुदक्ष इति सुदक्षः अदब्धव्रतप्रमतिर्वसिष्ठः अदब्धव्रतप्रमतिरित्यदब्धव्रत प्रमतिः वसिष्ठः सहस्रम्भरः सहस्रम्भरः शुचिजिह्वः सहस्रम्भर इति सहस्रम्भरः शुचिजिह्वो अग्निः शुचिजिह्व इति शुचिजिह्वः अग्निरित्यग्निः सगुंसीदस्व सीदस्व महान् महाघुम् असि असि शोचस्व शोचस्व देववीतमः देववीतम इति देववीतमः विधूमम् धूममग्ने अग्ने अरुषम् अरुषम् मियेद्य मियेद्य सृज सृज प्रशस्त प्रशस्त दर्शतम् प्रशस्तेति प्रशस्त दर्शतमिति दर्शतम् जनिष्वाहि हि जेन्यः जेन्यो अग्रे अग्रे अह्नाम् अह्नागुम् हितः हितो हितेषु हितेष्वरुषः अरुषो वनेषु वनेष्विति वनेषु दमे दमे सप्त
दमे दम इति दमे दमे सप्तरत्ना रत्ना दधानः दधानोऽग्निः अग्निर्होता होतानि निशसाद ससादा यजीयान् यजीयानिति यजीयान् ते वायुः वायुर्मातरिश्वा मातरिश्वा दधातु दधातोत्तानायै उत्तानायै हृदयम् उत्तानाया इत्युत्तानायै हृदयं यत् यद्विरिष्टम् विरिष्टमिति विरिष्टम् देवानां यः यश्चरति चरति प्राणथेन प्राणथेन तस्मै प्राणथेनेति प्राणथेन तस्मै च देवी देवी वषट् वषडस्तु अस्तु तुभ्यम् तुभ्यमिति तुभ्यम् सुजातो ज्योतिषा सुजात इति सुजातः ज्योतिषा सह सह शर्मा शर्मा वरोधम् वरोधमा आसदः असदः सुवः सुवरिति सुवः वासो अग्ने अग्ने विश्वरूपम् विश्वरूपपुंसम् विश्वरूपमिति विश्वरूपम् संव्ययस्व व्ययस्व विभावसो विभावसो इति विभावसो उदु उतिष्ठ तिष्ठस्वध्वर स्वध्वरा वा स्वध्वरेति सोऽध्वर अपानः नो देव्या देव्या कृपा कृपेति कृपा दृशे च भासा भासा बृहता बृहता सुषुक्वनिः सुषुक्वनिरा सुषुक्वनिरिति सुषुक्वनिः आग्ने अग्ने याहि सुषस्तिभिः सुषस्तिभिरिति सुषस्तिभिः मूलम् भजाम् वीरवतीम् विदेय पराज्येतनिरतिः परा च गोभिर्नक्षत्रम् पशुभिः समक्तम् अहर्भूयाद्यजमानाय मह्यम् अहर्नो अद्य सुभिते दधातु मूलन्नक्षत्रमिति यद्वदन्ति पराजीम् वाचामिररतिन्नुदामि शिवम् प्रजायै शिवमस्तु मह्यम् श्रियः कान्ताय कल्याण निधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्।